अब सर्व साधक भक्तगण कल्याणार्थम श्री गणेश पुराण अंतर्गत सर्व कामप्रद गणेश स्तोत्र, तत्पश्चात नवग्रह शांति हेतु नवग्रह कवच, उसी क्रम में श्री बटुक भैरव जी का अष्टोत्तर सतनाम स्तोत्र का पाठ सुने, जिनके सुनने मात्र से समस्त कार्यों की सिद्धि और नवग्रहों की शांति होती है। सर्वे ऊचुः यतो अनंत शक्तेरनंताश्च जीवा, यतो निर्गुणात् प्रमेया गुणास्ते, यतो भाति सर्वं त्रिधा भेद भिन्नं, सदा तं गणेशं नमामो भजामः। यतश्चाभिरासि जगत् सर्वमेतत्, तथाब्जासुनो विश्वगो विश्वगोप्ता, तथेन्द्रादयो देवो संघा मनुष्याः, सदा तं गणेशं नमामो भजामः। यतो वह्निभानुद्भवो भूर्जलं च, यतः सागराश्चन्द्रमा व्योमे वायुः, यतः स्थावरा जङ्गमा वृक्षसङ्घाः, सदा तं गणेशं नमामो भजामः। यतो दानवः किन्नरा यक्षसङ्घा, यतश्चारणा वारणा श्वापदाश्च, यतः पक्षिकीटा यतो विरुधश्च, सदा तं गणेशं नमामो भजामः। यतो बुद्धियज्ञाननाशो मुमुक्षोर्यतः सम्पदो भक्तसन्तोषिका स्युः, यतो विघ्ननाशो यतः कार्यसिद्धिः, सदा तं गणेशं नमामो भजामः। यतः पुत्रसम्पद्यतो वाञ्छितार्थो, यतो भक्तविघ्नास्तनेकरूपाः, यथा शोकमोहो यथा कामयेहो, सदा तं गणेशं नमामो भजामः। यतो अनन्तशक्तिः ससेको बभूव, धराधारणे अनेकरूपा च शक्तः, यतो अनेकधा स्वर्गलोकाहीनाः, सदा तं गणेशं नमामो भजामः। यतो वेदवाचो विकुण्ठा मनोभिः, सदा नेति नेतीति यत्ता गृह्णन्ति, परब्रह्मरूपं चिदानन्दभूतं, सदा तं गणेशं नमामो भजामः। श्रीगणेशवाच पुनरुचे गणाधीशः, स्तोत्रमेतत्पठेन्नरः, त्रिसन्ध्यं त्रिदिनं तस्य सर्वं कार्यं भविष्यति। यो जपेदष्टदिवसं श्लोकाष्टकमिदं शुभम्, अष्टवारं चतुर्थ्यां तु स्वष्टसिद्धिर्वाप्नुयात्। यः पठेन् मासमात्रं तु दशवारं दिने दिने, स मोचयेत् बन्धगतं राजबध्यं न संशयः। विद्याकामो लभेत् विद्यां, पुत्रार्थी पुत्रमाप्नुयात्, वाञ्छितां लभते सर्वानेकविंशतिवारतः। यो जपेत परया भक्त्या गजानन परो नरः, एवं मुक्ता ततो देवश्चन्तर्धानं गतः प्रभुः। श्री गणेश पुराणे उपासना खंडम श्री गणेशाष्टक नमः। ओम अथ नवग्रह कवचो। ओम श्रो मे पातु मार्तंडः, कपालं रोहिणीपतिः, मुखमंगारकः पातु, कंठं च शशिनंदनः, जठरं च शनिः पातु, जिह्वां मेदितिनन्दनः, पादौ केतुः सदा पातु, वाराः सर्वाङ्गमेव च, तथैवष्टौ दिशः पान्तु, नक्षत्राणि वपुः सदा, अंशौ राशिः सदा पातु, योगश्च स्थैर्यमेव च, सुचिरायुः सुखी पुत्री, युद्धे च विजयी भवेत्, रोगात् प्रमुच्यते रोगी, बन्धो मुच्येत बन्धनात्, प्रियं च लभते नित्यं, वृष्टिस्तस्य न जायते, यः करे धारये नित्यं, तस्य वृष्टिर्न जायते, पठनात् कवचस्यास्य सर्वं पापात् प्रमुच्यते, मृतवत्सा च या नारी, काकपन्ध्या च या भवेत्, जीववत्सा पुत्रवती भवत्येव न संशयः। एतां रक्षां पठेद्यस्तु
अंगम स्पृष्ट्वापि वा पठेत। श्री बटुक भैरव षष्ठोत्तर सतनाम स्तोत्रम नमः। ओम आपदुद्धारण बटुक भैरव स्तोत्रम। ओम मेरुपृष्ठे सुखासीनं देवदेवं जगद्गुरुं शंकरं परिपप्रच्छो पार्वती परमेश्वरं। श्री पार्वत्योवाचो भगवन् सर्वधर्मज्ञो सर्वशास्त्रागमादिषु आपदुद्धारणं मंत्रं सर्वसिद्धिप्रदं नृणां सर्वेषां च भूतानां हितार्थं वाञ्छितं मया विशेषतस्तु राज्ञां वै शान्तिपुष्टिप्रसाधनम् अंगन्यासकरन्यासो देहन्याससमन्वितं वक्तुमर्हसि देवेशो मम हर्ष विवर्धनो। ईश्वरवाचो शृणु देवी महामंत्र मामपदुद्धार हेतुकं सर्वदुःखप्रशमनं सर्वशत्रुविनाशनम् अपस्मारादिरोगाणां जुरादीनां विशेषतः नाशनं स्मृतिमात्रेण मंत्रराजिमं प्रिये। ग्रहरोगभयानां च नाशनं सुखवर्धनं स्नेहाद् वक्ष्यामि ते मंत्रं सर्वसारमिमं प्रिये। सर्वकामार्थदं पुण्यं राज्यभोगप्रदं नृणाम् आपदुद्धारणमिति मंत्रं वक्ष्यामि शेषतः। प्रणवं पूर्वमुद्धृत्य देवी प्रणवमुद्धरेत् बटुकायेति वै पश्चात् आपदुद्धारणाय च क्रुध्यं ततः पश्चात् बटुकाय पुनः क्षपेत्। देवी प्रणवमुद्धृत्य मंत्रोद्धारमिमं प्रिये। मंत्रोद्धारमिमं देवी त्रैलोक्ये चाति दुर्लभम् अप्रकाशिमं मंत्रं सर्वशक्तिसमन्वितं स्मरणादेव मंत्रस्य भूतप्रेतपिशाचकाः विद्रवन्त्यतिभीता वै कालरुद्रादेव प्रजाः। पठेद्वा पाठयेद्वापि पूजयेद्वापि पुस्तकं नाग्निचौरभयं तस्य ग्रहराजभयं तथा न च मारीभयं किंचित् सर्वसुखवान् भवेत्। आयुरारोग्यमैश्वर्यं पुत्रपौत्रादि सम्पदाः भवन्ति सततं तस्य पुस्तकस्यापि पूजनात्। न दारिद्र्यं न दौर्भाग्यं नापदां भयमेव च। पार्वती उवाचो कैकेयभैरवो नाम आपदुद्धारणो मतः त्वया च कथितो देवो भैरवः कल्पवित्तमः। तस्य नाम सहस्राणि युतान्यर्बुदानि च सारमुद्धृत्य तेषां वै नामाष्टशतकं वदो। यानि संकीर्तयन्मर्त्यः सर्वदुःखविवर्जितः सर्वान् कामान् वाप्नोति साधकः सिद्धिमेव च। ईश्वरोवाचो शृणु देवी प्रवक्ष्यामि भैरवस्य महात्मनः आपदुद्धारणस्येदं नामाष्टशतमुत्तमम्। सर्वपापहरं पुण्यं सर्वापत्तिविनाशनं सर्वकामार्थदं देवी साधकानां सुखावहं। सर्वमङ्गलमाङ्गल्यं सर्वोपद्रवनाशनम् आयुष्करं पुष्टिकरं श्रीकरं च यशस्करं। नामाष्टकशतस्यास्य छन्दोऽनुष्टुप् बृहदारण्यको नामो ऋषिर्देवोऽथ भैरवः। अष्टबाहुं त्रिनयनमिति बीजं समाहितं शक्तिकं कीलिकं शेखो मृष्टसिद्धौ नियोजयेत्। सर्वकामार्थसिद्ध्यर्थं विनियोगः प्रकीर्तितः देहान्तन्यासिकं चैव पूर्वं कुर्याच्च साधिकः। ह्रीं बीजं बटुकः शक्तिः प्रणवः कीलिकं मतम् आरोग्यायुरभीष्टे श्री सिद्ध्यर्थं विनियुज्यते। भैरवं मूर्धन् विन्यस्य ललाटे भीमदर्शनं नृत्योर्भूतहननं सारमेयानुगं भ्रुवोः कर्णयोर्भूतनाथं च प्रेतवाहं कपोलयोः नासापुटौष्टयोश्चैव भस्माङ्गं सर्पभूषणम् अनादिनाथं सौम्ये च शक्तिहस्तं गले नशेत्
स्कन्धयोर्दैत्यशमनं बाहोरतुलतेजसं पाणियो कपालिनं न्यस्यो हृदये मुण्डमालिनं शान्तं वक्षस्थले न्यस्यो स्तनयो कामचारिणम् उदरे च सदा तुष्टं क्षेत्रेशं पार्श्वयोस्तथा क्षेत्रपालं पृष्ठदेशे क्षेत्रज्ञं नाभिदेशिके पापौघनाशनं कट्यां पटुकं लिङ्गदेशिके गुदे रक्षाकरं न्यस्यो सोर्वं रक्तलोचनं जानुनोर्घुरारावं जङ्घयो रक्तपाणिकं गुल्फयोः पादुका सिद्धं पादपृष्ठे सुरेश्वरम् आपादमस्तकं च आपादुद्धारकं तथा पूर्वे डमरुहस्तं च दक्षिणे दण्डधारिणं खड्गे हस्तं पश्चिमे च घण्टावादनमुत्तरे आग्नेयामग्निवर्णं च नैऋत्यं च दिगम्बरं वायव्यं सर्वभूतस्थो ईशान्यं चाष्टिसिद्धिदम् ऊर्ध्वं खेचारिणं न्यस्यो पाताले रौद्ररूपिणम् एवं न्यस्य च देहेषु खड्गेषु ततो निषेत् रुद्रमङ्गुष्ठयोर्न्यस्यो तर्जन्योस्तु शिखीमुखं शिवं मध्यमयोर्मयोर्न्यस्यानामिकायां त्रिशूलिनं ब्रह्माणं तु कनिष्ठायां तलयोस्त्रिपुरान्तिकं मांसासिनं कराग्रे तु करपृष्ठे दिगम्बरं हृदये भूतनाथाय आदिनाथाय मूर्धनि आनन्दपदपूर्वाय नाथायाथ शिखासु च सिद्धस्थावरनाथाय कवचे विन्यसेत्तथा सहजानन्दनाथाय नसे नेत्रत्रयेषु च परमानन्दनाथाय अस्त्रं च प्रयोजयेत् एवं न्यासविधिं कृत्वा यथावत् तदनन्तरं ध्यायेच्चैव महेशानि साधका सर्वसिद्धये। ॐ ध्यानं तस्य प्रवक्ष्यामि यथा ध्यात्वा पठेन्नरः शुद्धिस्फटिकशङ्काशं सहस्रादित्यवर्चसं नीलजीमूतशङ्काशं नीलाञ्जनसम्प्रभम् अष्टबाहुं त्रिनयनं चतुर्बाहुं दुबाहुकं दंष्टाक्रालवदनं नूपुरारावशङ्कुलं भुजङ्गमेखलं देवम् अग्निवर्णसरोरुहं दिगम्बरं कुमारेशं बटुकाख्यं महाबलं खट्वाङ्गमसिपासौ च शूलं दक्षिणभागतः डमरूं च कपालं च वरदं भुजगं तथा अग्निवर्णसमोपेतं सारमेयशमन्वितं ध्यात्वा जपेत् सुसन्तुष्टः सर्वान् कामान् वाप्नुयात् सात्विकध्यानो वन्दे बालं विस्फटिकसदृशं कुन्तलोद्भासिवक्त्रं दिव्याकल्पैर्नवमणिमयै किङ्कणीनूपुराढ्यै दीप्ताकारं विशदवदनं सुप्रसन्नं महेशं हस्ताब्जाभ्यां पटुकमनिशं शूलखड्गौदधानं राजसध्यानो उद्यद्भास्करसन्निभं त्रिनयनं रक्ताङ्गराजस्त्रजं स्मेरास्यं वरदं कपालमभयं शूलं दधानं करैः नीलग्रीवमुदारभूषणयुतं सीतांशुखण्डोज्ज्वलं बन्धुकारुणवाससंभयहरं देवं सदा भावयेत् तामसध्यानं ध्यायेत् त्रैलोक्यकान्तं शशिशकलधरं मुण्डमालं महेशं दिग्वस्त्रं पिङ्गकेशं डमरुमथश्रुणिं शूलखड्गौदधानं नागं घण्टां कपालं करसरसिरुहैर्बिभ्रतं भीमदंष्ट्रं सर्पाकल्पं त्रिनेत्रं मणिमयबिलसत्किङ्कणीनूपुराढ्यं श्रूपध्यानो करकलिते कपालः कुण्डलीदण्डपाणि तरुणति इमिरनीलव्यालयज्ञोपवीति कृतु समय सपर्याविघ्नविच्छेदे हेतुर्जयति बटुकनाथा सिद्धिदा साधिकानां ध्यात्वा जपेत् सुसंगृष्टः सर्वान् कामान् वाप्नुयात्
आयुरारोग्यमैश्वर्यं सिद्ध्यर्थं विनियोजयेत्। ओम श्री बटुक भैरव नामाष्ट शतका पदोद्धारणो स्तोत्र मंत्रस्य बृहदारण्य कृषि श्री बटुक भैरवो देवता अनुष्टुप छंदः ह्रीं बीजं बटुकायति शक्ति प्रणवः कीलिकम् अभीष्ट सिद्ध्यर्थे पाठे जपे विनियोगः। राम वाम अंगुष्ठाभ्यां नमः ह्रीं ह्रीं तजनीभ्यां नमः ह्रूं ह्रूं मधुमाभ्यां नमः वषट् ह्रैं वैं मनकाभ्यां ओम वम कंशकाभ्यां वषट् हरावः करतलकष्टाभ्यां पठो। ओम राम राम हृदयाय नमः ह्रीं ह्रीं श्रीसे स्वाहा ओम ह्रूं ह्रूं सुखाय वषट् ह्रैं वैं कवचाय हुं ह्रौं ह्रौं नेतृत्याय वषट् ओम राहवः अस्त्राय फटो। नमस्कार। अग्नि अति तीक्ष्ण महाकाय कल्पांत दहनोपमः भैरवाय नमस्तुभ्यं अनुज्ञां दातुमर्हसि। शान्तं पद्मासनस्थं शशिमुकुटधरं चोन्नतांगं त्रिनेत्रं शूलं खड्गं च वज्रं परशुमुशलके दक्षिणांगे वहन्तं नागं पाशं च घण्टां नलिनकरयुतं साङ्कुशं वामभागे नागालङ्कारयुक्तं स्फटिकमणिनिभं नौमि तत्त्वं शिवाख्यं ह्रीं ह्रौं नमः शिवाय। स्तोत्र। ओम भैरवो भूतनाथश्च भूतात्मा भूतभावनो क्षेत्रग्रह क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट श्मशानवासी मांसासी खर्पराशी स्मरान्तकः रक्तपः पानपः सिद्धा सिद्धिदा सिद्धिसेविताः कंकालः कालशमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गल्लोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृतो कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिसखी च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारिकः धूर्तो दिगम्बरः सौरी हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः खडाधारः सर्पयुक्तः शिखी सखा भूधरो भूधराधीशो भूपतिर्भूतरा भूधरात्मजः कंकालधारी मुंडी च नागयज्ञोपवीतकः जम्बो मोहनस्तंभी मारणाक्षोभणस्तथा शुद्धो नीलांजनप्रख्यो दैत्यः मुंडभूषितः बलिभुग्बलि भुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिखेवितः कामी कलानिधि कान्तः कामनी बस्कृतवशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरिति यूहि अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया एते कथितं देवी रहस्यं सर्वकामिकं यदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चन च भूतभयं तथा न चामारी भयं तस्य गैराजभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान् मानवः क्वचित् पातकानां भयं नैयाः पठेत् स्तोत्रमुत्तमं मारी भये राजभये तथा चौराग्निजे भये औत्पातिक भये चैव तथा दुःस्वप्नजे भये बन्धने च तथा घोरे पठेत् स्तोत्रमुत्तमं सर्वं प्रशममायाति भयं भैरव कीर्तनात् एकादशसहस्रं तु पुरश्चरणम् उच्यते यस्त्रिसन्ध्यं पठेद्देवी संवत्सरं तन्द्रितः सा सिद्धिम् आप्नुयादिष्टां दुर्लभामपि मानवैः षड्मासात् भूमि कामस्तु जपित्वा प्राप्नुयान् महीम्।
राजशत्रुविनाशार्थं जपेन मासाष्टकं यदि रात्रौ भारत्रयं मृत्यो राजानं वशमानयेत्। धनार्थं च सुतार्थं च दारार्थं यस्तु मानवः पठेन मास्त्रियं देवी वारमेकं तथा निशि। धनं पुत्रान् तथा दारान् प्राप्नुयान्नात्र संशयः। रोगी रोगात् प्रमुच्येतो बद्धो मुच्येत बन्धनात्। भीतो भयात् प्रमुच्येतो देवी सद्यो न संशयः। निकटैश्चापि यो बद्धः कारागृहे निपातितः शृङ्खलाबन्धनं प्राप्तः पठेच्चेदं दिवानिशं। यान् यान् समीहते कामांस्तान् प्राप्नोति निश्चितम्। अप्रकाशमिदं गुह्यं न देयं यस्य कश्चितो शुकुलीनाय शान्ताय ऋजुवेदम्भवर्जिने। दद्यात् स्तोत्रमिदं पुण्यं सर्वकामफलप्रदम्। इति श्रुत्वा ततो देवी नामाष्टशतमुत्तमं सन्तोषं परमं प्राप्य भैरवस्य प्रसादतः भैरवस्य प्रसन्नाभूत् सर्वलोकमहेश्वरी। भैरवस्तु प्रहष्टोऽभूत् सर्वज्ञः परमेश्वरः। जजाप परया भक्त्या सदा सर्वेश्वरेश्वरी। श्रीरुद्रयामलतन्त्रे आपदुद्धारणं नाम श्रीबटुकभैरवाष्टोत्तरशतनाम स्तोत्रं नमः। ओम